अस्मत् श्री गुरुचरणारविन्दाभ्यां नमः। श्रीरामचन्द्रपदब्रह्मणे नमो नमः। चूडामणिकृतविधौ वलयीकृतवासुकिः भवो भवतु भव्याय लीलाताण्डवपण्डितः। चिन्तनावसरे आत्मनिरूपणे नैयायिकः कथम् अतिरिक्तरूपेण आत्मानं नवमद्रव्यरूपेण स्वीकरोति इति अस्माभिः दृष्टमासीत्। तदनन्तरम् आत्मा इति अतिरिक्तपदार्थः किमर्थं शरीरे वा इन्द्रिये वा मनसि वा तदेव आत्मा कर्तुं सम्यक् स्यात्, अतिरिक्तस्य आवश्यकता किमिति चार्वाकमतम् आसीत्। शरीरस्य उपचय अपचयैः तत्र वृद्धिः वा हानिः वा भवति। बाल्ये यत् शरीरम् आसीत् तद् नश्यति, स्थाविरे यत् शरीरमस्ति तद् अन्यत् भवति। अतः बाल्ये अनुभूतानां स्मरणं स्थविरे न स्यात्, किन्तु इदानीं भवति खलु अस्माकं स्मरणे। अतः शरीरः न आत्मा इति अस्माभिः तत्र तिरस्कृतं। तदेव इन्द्रियविषये अपि इन्द्रियाणाम् उपघाते तदा यदा इन्द्रियमेव कारणमपि भवतु कर्ता अपि भवतु इति आत्मानम् इन्द्रियरूपेण तत्र वयं वदामः चेत् यदि इन्द्रियाणां नाशे सति कालवशात् अदृष्टवशात् नाशे सति तदा तत्र आत्मनः अपि नाशः भवेत् खलु। तदा कथम् उपघाते कथं स्मरणं भवेत्? किन्तु यद्दृष्टम् एकेन यद्दृष्टं तदनन्तरं कालान्तरेण चक्षुः नश्यति चेदपि स्मरणं भवति खलु। तत् कथम्? अतः इन्द्रिये आत्मानम् एवं स्थापयितुं न शक्यते इति नैयायिकैः तत्रापि तिरस्कृतम् आसीत्। मनसि भवतु नित्यमेव खलु इत्युक्ते मनसः अणुत्वम् अस्ति खलु, अणुः प्रत्यक्षयोग्यः नास्ति, महत्परिमाणं तत्र अपेक्षते। अतः मनस्यपि वयं कर्तुं न शक्नुमः इति तत्रापि नैयायिकैः चार्वाकमतखण्डनम् आसीत्। तदा गौतमवादी किं वदति? क्षणिकविज्ञानं स्वीकरोतु। तेषां क्षणिकविज्ञानं नाम द्वितीयक्षणे एव नश्यति, केवलं धारा वर्तते। तद्धारापि सः प्रवृत्तिज्ञानधारा इति आलयधारा इति अपि आलयविज्ञानधारा प्रवृत्तिविज्ञानधारा इति वदति। यत्र अवभासः भवति घटपटादीनां तत्र वदति सः प्रवृत्तिविज्ञानधारा इति। सुषुप्तादौ यत्र अवभासः न भवति तत्र आलयधारा इति वदति। एवं स्वीकारेण सम्यक् भवति इति बौद्धमतानां वादः। किन्तु तदा विज्ञानधारा, ज्ञानम् इत्युक्ते सविषयकमेव भवेत्। यदि निर्विषयकत्वम् इति चेत् ज्ञानरूपेण प्रमाणाभावात् तत्र कर्तुं न शक्यते। यदि सविषयकत्वम् इत्युक्ते जगद्विषयकत्वं वा या यत्किञ्चित् विषयकत्वं वा, यावद्विषयकत्वम् इति चेत् सर्वेषां सर्वज्ञत्वं सिद्ध्यति। यदि यत्किञ्चित् विषयत्वम् इति वदामः तस्य एकस्मिन् अस्ति घटस्य एव ज्ञानं स्यात्, किमर्थं पटस्य ज्ञानं तत्र नास्ति, किमर्थम् अन्यस्मिन् मृगस्य ज्ञानं नास्ति, पक्षिणः ज्ञानं नास्ति इत्यादिकं तत्र वर्तते, विनिगमनाग्रहः वर्तते इति तत्र। तदेव सुषुप्तावपि अवभासः भवत्येव खलु। तदा विज्ञानधारा सर्वदा वर्तते चेत् तत्र एवमादीनि उक्त्वा तेषामपि क्षणिकविज्ञानम् एव आत्मा इति स्वीकर्तुं नैयायिकः नाङ्गीकरोति। एतावत्पर्यन्तम् अस्माभिः दृष्टम् अस्ति। इदानीम् अद्वैतवेदान्तवादी वदति, अस्तु तर्हि क्षणिकविज्ञाने गौरवः अस्ति, अतिशयरूपज्ञानं स्वीकरणीयम् इति उक्तं खलु बहुधानं। एवं कल्पनादिकम् अति गौरवं स्यात् इति नैयायिकैरपि उक्तम् आसीत्। क्षणिकविज्ञाने गौरवात् नित्यविज्ञानमेव आत्मा। अस्माकं मध्ये तु क्षणिकविज्ञानं नास्ति, नित्यविज्ञानमेव आत्मा भवति खलु, तत् स्वीकर्तुं शक्यते भवद्भिः इति। तदा तदपि विज्ञानमेव खलु। यत्र कुत्रापि विज्ञानं ज्ञानम् इत्यस्ति चेत् सविषयकत्वमेव भवेत्। यदि सविषयकत्वं नास्ति इति वदामः, निर्विषयकत्वम् इत्युक्ते ज्ञानस्य सिद्धिः न भवेत्। अत्रापि सविषयकत्वं वा निर्विषयकत्वं वा किमस्ति तत्र? अत्रापि यावत् जगद्विषयकत्वं वा अन्यदा यत्किञ्चिदपि विषयत्वं वा, अत्रापि तदेव प्रश्नः वर्तते। अतः अत्रापि नैयायिकः नाङ्गीकरोति। किन्तु वेदान्ती एवं तत्र उदाहरणानि प्रदर्शयति। अविनाशी वा अरेयम् आत्मा इति बृहदारण्यक उपनिषत् आसीत्। तत्र गार्ग्यं प्रति उक्तवान्। तदा अरे अयम् आत्मा अविनाशी इति बृहदारण्यके अस्ति। तदेव सत्यं ज्ञानम् अनन्तं ब्रह्म इति तैत्तिरीय उपनिषत् वर्तते। इत्यादि श्रुतयश्च श्रुतौ एव वर्तते खलु, श्रुतिप्रमाणं भवन्तः स्वीकुर्वन्ति खलु। अतः
तद् नित्यविज्ञानमेव आत्मा भवति इति तेषां वादः। इति चेत् न नैयायिका वदति तस्य सविषयकत्व असम्भवस्य दर्शितत्वात्। प्रथममेव बौद्धानाम् अस्माकं दर्शितमेव तत्र सविषयकत्वं नास्ति। तत् यत्र विषयकत्वस्य असम्भवः भवति सः ज्ञानरूपेण न स्वीक्रियते। निर्विषयस्य ज्ञानत्वे मानाभावात्। यतः निर्विषयमस्ति इति चेत् तत्र ज्ञानत्वे प्रमाणं किञ्चिदपि नास्ति। सविषयकत्वस्यापि अननुभवात्। अत्र सविषयकत्वं यत्र अस्ति तत्रापि अननुभवः एव भवति। विषयकत्वं यदा घटः अयं घटः इति ज्ञानं तु अस्माकम् अस्ति, घटः आत्मा इति ज्ञानं तु न भवति खलु, तत्र अनुभवः न भवति इत्यादयः सविषयकत्वस्यापि अननुभवात्। अतः विज्ञानादिभिन्नः नित्यः आत्मा इति सिद्धम्। विज्ञानं क्षणिकविज्ञानं वा भवतु नित्यविज्ञानं वा भवतु तेषां भिन्नः एव आत्मा, नित्यः आत्मा इति नैयायिकैः उक्तमासीत्। न्यायमते वादम् एवम् अस्ति। सत्यं ज्ञानम् इत्युक्तं खलु, तत्र श्रुतिप्रमाणस्य का गतिः इत्युक्ते सत्यं ज्ञानम् अनन्तं ब्रह्म इति खलु उक्तं। ब्रह्मविषये उक्तं, जीवात्मविषये खलु, जीवात्मविषये वा उक्तमस्ति नास्ति खलु इति। जीवे तु न उपयुज्यते। यतः ज्ञान अज्ञान सुखित्वा दुःखित्वादिभिः जीवानां भेदसिद्धौ सुतराम् ईश्वरभेदः सिद्ध्यते। जीवानां मध्ये एकस्य ज्ञानं भवति, एकस्य अज्ञानम् अस्ति, एकस्य एतावत्पर्यन्तं ज्ञानम्, अन्यस्य अन्यत्पर्यन्तं ज्ञानम्। एतावत् एकस्य सुखम् अस्ति, एकस्य दुःखित्वं सुखित्वम् एवमादीनि भेदाः वर्तन्ते। यदि जीवानां मध्ये एव एतादृशाः भेदाः सन्ति चेत् सुतराम् ईश्वरे जीवे भेदः अवश्यं भवत्येव खलु इति नैयायिकानां मतम्। अन्यथा बन्धमोक्षव्यवस्था अनुपपत्तेः। अन्यथा यदि भेदः नास्ति चेत् अद्वैतवेदान्तमते तु सर्वदा वयं मुक्ताः एव, एवं जानीमः चेत् मुक्तामः, अन्यथा बद्धाः भवन्ति इति तेषां वादः। तदन्यत्। अत्र किं वदति, यदि एवम् ईश्वरे जीवानां च भेदः नास्ति चेत् तदा बन्धमोक्षव्यवस्था अनुपपत्तिः। अयं बद्धः अयं मुक्तः इति बन्धः वा मोक्षः वा उपपत्तिः न स्यात् खलु इति नैयायिकानां वादः। योऽपि ईश्वर अभेदबोधकः वेदः सोऽपि तदभेदेन तदीयत्वं प्रतिपादयन् स्तौति अभेदभावनया एव यतितव्यम् इति वदति। तत्त्वमसि इति वाक्यमस्ति खलु, तत् त्वमसि श्रुतिः अस्ति खलु, तस्य का गतिः, तदपि न अङ्गीकरोति भवान् इत्युक्ते यः योऽपि ईश्वर अभेदबोधकः वेदः, ईश्वरस्य अभेदबोधकः बोधकरूपेण वदति, सोऽपि तदभेदेन तदीयत्वं प्रतिपादयन्। तदभेदेन तदीयत्वं तथा ब्रह्म इव ब्रह्मसदृशः भवति, न ब्रह्म भवति जीवः इति तदीयत्वं प्रतिपादयन् वयम् अभेदभावनया एव, अभेदभावना वयमपि तावदेव ब्रह्म इव अस्माभिरपि यतितव्यम् इत्येव तेषां वादः। अत एव सर्वे आत्मानः समर्पिताः इति श्रूयते। अत एव सर्व एव आत्मानः समर्पिताः इति श्रुतिः अस्ति। सर्व आत्मानः समर्पिताः कुत्र समर्पिताः? सर्वे आत्मानः कुत्र समर्पिताः? समर्पणं नाम किमस्ति? यदि भेदः नास्ति चेत् अभेदे समर्पणम् इति वार्ता एव न दृश्यते खलु। समर्पणम् इत्युक्ते तत्र द्वयं भवितव्यं, तत्र भेदः अवश्यं भवेत् इति श्रूयते। तदा वदति मोक्षदशायाम् अज्ञाननिवृत्तो अभेदः जायते। भवतु, यदि यस्य मोक्षः स्यात्, मोक्षदशायाम् अज्ञानं नास्ति तस्य समीपे, अज्ञाननिवृत्तौ, तदा अभेदः जायते, तदा ब्रह्म एव भवति सः इति इत्यपि न, एवं वक्तुमपि न शक्यते। किमर्थं न शक्यते इत्युक्ते भेदस्य नित्यत्वेन। यदि ईश्वरे जीवे भेदः वर्तते, भेदः नित्यः, नित्यत्वात् तस्य नाशः असम्भवः, अतः भेदः कदापि न नश्यति। यदि कथञ्चित् वयं वदामः भेदनाशेपि व्यक्तिद्वयं स्थास्यत्येव, यदि भेदनाशेपि तत्र व्यक्तिद्वयम् एव वर्तते। कथम् इत्युक्ते वदति न च द्वित्वमपि नश्यति। यदा भेदः नश्यति,
आत्मयोः जीवात्मनोः तदा द्वित्वमपि जीवात्मा परमात्मा इति तदपि नश्यति खलु इति न वाच्यम् एवं न वाच्यं यतः तव तव मते किं भवति ब्रह्मणि निर्धर्मकः भवति ब्रह्मणि किञ्चिदपि नास्ति सुखमपि नास्ति दुःखमपि नास्ति किञ्चिदपि नास्ति तत्र निर्धर्मके धर्म तत्र निर्धर्मके ब्रह्मणि वयं वदामः सत्यत्व अभावेपि सत्यत्व ब्रह्मणे सत्यं नास्ति अतः सत्य आश्रयः ब्रह्म ज्ञान आश्रयः ब्रह्म आनंद आश्रयः ब्रह्म किन्तु ब्रह्म सत्यं न भवति ब्रह्म आनन्दं न भवति ब्रह्म आनन्दम् इत्युक्ते आनन्दवान् भवति आनन्दः न भवति एवं सत्यत्व अभावेपि सत्यस्वरूपं तत् तत् ब्रह्म सत्यस्वरूपम् इति स्वरूपज्ञानमेव तत्र स्वरूपेण वर्तते किन्तु ब्रह्म सत्यं न भवति ब्रह्मे सत्यम् आश्रितं भवति सत्यवान् भवति ब्रह्म ज्ञानवान् भवति ब्रह्म आनन्दवान् भवति ब्रह्म सत्यत्व अभावेपि सत्यस्वरूपं तत् इतिवत् तथैव द्वित्वाभावेपि द्वित्व अभावेपि व्यक्तिद्वयात्मकौ तौ इति सुवचत्वात् कस्य तत्र अभेदः कयोः तत्र अभेदः इति तत्र वर्तते खलु कयोः इत्युक्ते तयोः तदा तौ कौ इत्युक्ते किं भवति जीवः आत्मा परमात्मा इति जीवात्मा परमात्मा इति वक्तुमेव शक्यते खलु अतः व्यक्तिद्वयात्मकौ तौ इति सुवचत्वात् यदि अभेदः यदि वक्तुं वयं प्रवर्तामः तथापि व्यक्तिद्वयात्मकौ ताविति सुवचत्वात् व्यक्तिद्वयं तत्र वर्तते एव तदा वेदान्तवादी किं वदति मिथ्यत्व अभावः अधिकरणात्मकः तत्र सत्यत्वम् अस्ति तत्र इति वदन्तः खलु सत्यत्वं नाम किमपि नास्ति मिथ्यत्व अभावः अस्माकम् अभावः अधिकरणं भवति अस्माकं मते इति वेदान्तवादी वदति अतः सत्यत्वम् इति तदा एकत्व अभावः व्यक्तिद्वयात्मकः द्वित्वमित्यप्युच्यते अस्माकं मतेपि एवमेव उच्यते एकत्वाभावः द्वयोः एकत्वाभावः अस्यापि एकत्व जीवस्यापि एकत्वाभावः ईश्वरस्यापि एकत्वाभावः इति वदामः अस्माकं मतमपि स्वीक्रियतां यदि अभावः एव अधिकरणे वर्तते चेत् अस्माकमपि एकत्वाभावः वर्तते अधिकरणे प्रत्येकम् एकत्वेपि कथम् इत्युक्ते प्रत्येकम् एकत्वेपि पृथिवीजलयोः न गन्धः इति उभयं नैकम् इत्यस्य सर्वजनसिद्धत्वात् उभयभावः अस्माभिः दृष्टमेव वर्तते खलु प्रत्येकम् एकत्वं पृथिवी एकत्वं तत्र जलमपि एकत्वं द्वयोः यदा वदामः पृथिव्यां गन्धः अस्ति जले गन्धः नास्ति किन्तु पृथिवीजलयोः इति वदामः उभयभावः सिद्धि पृथिवीजलयोः गन्धः नास्ति न गन्धः इति सिद्ध्यते तथैव न एकम् उभयं न एकं जीवात्मा परमात्मा न एकं सर्वजनसिद्धत्वात् उभयभावः सर्वजनसिद्धः एव अस्माभिः दृष्टमेव अस्ति योऽपि तदानीम् अभेदप्रतिपादकः वेदः सोऽपि निर्दुःखत्वादिना साम्यं प्रतिपादयति तदा यदि यः अपि वेदः तदानीम् अभेदप्रतिपादकः ईश्वरे जीवे च अभेदप्रतिपादकेन यः वेदः उक्तः सः अपि तत्र निर्दुःखत्वादिना दुःखं नास्ति इति कारणात् यतः तस्यापि दुःखं नास्ति तस्यापि रागद्वेषं नश्यति मिथ्याज्ञानं नास्ति अतः रागद्वेषं नास्ति अतः धर्माधर्मो न जायेत अतः सुखदुःखादिकं तत्रापि नास्ति ईश्वरवत् जीवेपि न भवति अतः निर्दुःखत्वादिना साम्यं प्रतिपादयति तयोः साम्यम् ईश्वरे परमात्मनि च साम्यत्वम् अस्ति यदा सम्पदादिके पुरोहितोऽयं राजा संवृत्तः इति यदि पुरोहितस्य समीपे सम्पदा अधिकम् अस्ति आढ्यम् अस्ति आढ्यः सः यदा राजावत् तदा किं वदामः अयं पुरोहितः राजा संवृत्तः इति राजावत् वर्तते आढ्यः वर्तते इत्यर्थः राजा स्वयं न भवति सः अत एव निरञ्जनः परमं साम्यम् उपैति इति श्रूयते एतदपि श्रुतिः निरञ्जनः अञ्जनः इत्युक्ते बन्धादिकं सुखदुःखादिकं वा तत्र बन्धनार्थं रागद्वेषादिकं वा तत् अञ्जनं भवति
तत् निरञ्जनः इत्युक्ते तत्र नास्ति सुखदुःखादिकं यत्र रागद्वेषादिकं नास्ति सः निरञ्जनः सः परमं साम्यम् उपैति साम्यं भगवतः साम्यं परमं साम्यम् उपैति साम्यमेव भवति सः कदापि न ईश्वरः न भवति परमात्मा न भवति तदेव एतत् पर्यन्तं जीवात्मनः विषयम् उक्तम् इदानीम् ईश्वरः प्रथमम् उक्तं खलु सत्यं ज्ञानम् अनन्तं ब्रह्म ब्रह्मपरम् इति उक्तं नैयायिकैरेव अङ्गीकृतं तत्र ईश्वरोऽपि ज्ञानसुखात्मा इदानीं नैयायिकः ईश्वरः अपि न ज्ञानसुख आत्मा ईश्वरं ज्ञानात्मा इति वा सुखात्मा इति वा वयं वक्तुं न शक्नुमः किन्तु ज्ञानादि आश्रयः ज्ञानवान् भवति सुखवान् भवति एवं भवति किन्तु ज्ञानादि आश्रयः भवति स्वयं न सः ज्ञानं न भवति सुखं न भवति एवं न भवति नित्यं विज्ञानम् आनन्दं ब्रह्म इत्यादौ विज्ञानपदेन ज्ञानाश्रयः एव उक्तः नित्यं विज्ञानम् आनन्दं ब्रह्म इति वर्तते तत्र विज्ञानपदेन किमुक्तं ज्ञानाश्रयः एव उक्तः ज्ञानस्य आश्रयः परमात्मा इत्येव उक्तः यः सर्वज्ञः स सर्ववित् इत्यनुरोधात् सर्वज्ञः इत्युक्ते सर्वं ज्ञातवान् सर्वज्ञः इति सर्वज्ञानवान् इति खलु अर्थः तदेव यः सर्वज्ञः सः सर्ववित् सर्वं यः जानाति सः सर्वज्ञः इत्यनुरोधात् सः ज्ञानाश्रयः भवति ज्ञानं स्वयं न भवति ईश्वर इति आनन्दम् इत्यस्यापि आनन्दवत् इत्यर्थः यदि आनन्दम् इत्युक्तं खलु ज्ञानम् आनन्दं ब्रह्म सुखम् इत्यादिकं वर्तते खलु आनन्दम् इत्युक्ते हर्ष आदित्वान् मत्वर्धीयोत्स्प्रत्ययः इति आनन्दशब्दः अस्ति आनन्दशब्दस्य आनन्दवान् इति मधुमन्तः पदम् अस्ति खलु तत्र मत्वर्धीयः तत्र हर्ष आदित्वात् मत्वर्धीयः तत्र अच् प्रत्ययः आनन्दशब्दस्य अच् प्रत्ययः तत्र वर्तते तत्र भवति अतः आनन्दम् इति भवति कथं भवान् एवं वक्तुं शक्यते इत्युक्ते अन्यदा पुल्लिङ्गत्वापत्तेः यदि आनन्दवान् इति मत्वर्धे एव आनन्दम् इति नपुंसकलिङ्गे वर्तते अन्यदा तु आनन्दः इति तदा ब्रह्मा आनन्दः इति पुल्लिङ्गे एव वक्तव्यम् अस्ति आनन्दम् इति उक्तत्वात् आनन्दवान् ब्रह्म इत्येव आनन्दस्य आश्रयः ब्रह्म इत्येव स्वीकरणीयं भवति इति आनन्दोऽपि आनन्दः इत्युक्ते किम् आनन्दः इति वस्तुः अस्ति वा इति चेत् दुःखाभावे उपचर्यते यत्र दुःखं नास्ति तत्र आनन्दः इति उच्यते तावदेव तदा भाराद्यपगमे सुखी सम्पृक्तोऽहम् इतिवत् यदि श्रमिकः भारं वहति तदनन्तरम् आगत्य यदि आतपे भारं वहति तदा तद् क्लेशः भवति तस्य तदनन्तरं तत्र भारं भुवि स्थाप्य तत्र वृक्षच्छायायाम् आगच्छति चेत् सुखम् अनुभवति नाम सुखं नास्ति तस्य क्लेशः तत्र नष्टः भवति दुःखाभावः एव सुखः इति तदेव अस्तु वा नैयायिकानामपि एकमते वदन्ति अस्तु वा तस्मिन् आनन्दः ब्रह्मणि आनन्दः भवतु वयम् अङ्गीकुर्मः किन्तु न तु असौ आनन्दः किन्तु ब्रह्म आनन्दस्वरूपः नास्ति आनन्द आश्रयः एव असुखम् इति श्रुतेः असुखम् इत्युक्ते सुखभिन्नः सुखमपि परमात्मनि नास्ति यतः ब्रह्मणि नास्ति ब्रह्मणि निर्धर्मकः खलु ब्रह्मणि किञ्चिदपि नास्ति सर्वेषाम् आश्रयः एव स भवति इति तत्र सः वदति न सुखभिन्नं न सुखम् असुखभिन्नम् इति किमर्थं स्वीकरणीयं न विद्यते सुखं यस्याय कुतो न अर्थः स्वीकरणीयम् इति बहुव्रीहिसमासः तत्र अन्यपदप्रधानः भवति खलु बहुव्रीहिसमासः न विद्यते सुखं यस्य इति स्वीकरणीयं खलु इत्युक्ते न क्लिष्टकल्पनापत्तेः एवं वयं तत्पुरुषसमासे वदामः चेत् अन्यत् एवम् अन्यपदार्थप्रधान बहुव्रीह्यां क्लिष्टकल्पना तावत् कल्पना एव क्लिष्टेन तत्र अस्माकं स्वीकरणीयं भवति तत्तु प्रकरणे विरोधः भवति यतः तत्र बृहदारण्यक उपनिषदेव तद्
अत्रैव सर्वमपि उक्तम् अन्यत् मन्त्रे अपि तत्र आगच्छति अशुकम् इति अस्थूलम् अनणु अहृष्वम् अधिगम् अलोहितम् अस्नेहम् अक्षायम् इति सर्वत्र नैतत्पुरुषसमासे एव वर्तते कुत्रापि बहुव्रीहिसमासे नास्ति अतः नैतत्पुरुषसमासे एव वर्तते तत्र एव अशुकम् इत्यपि वर्तते अतः तत्र वयं एकस्यैव बहुव्रीहिसमासं कुर्मः चेत् प्रकरणविरोधः भवति सर्वत्र तत्र समन्वयः न भवति इति आनन्दम् इत्यत्र मत्वर्धीय अत्स्मृत्य विरोधात् चेति संक्षेपः यदि अशुकम् इत्यत्र वयम् इदानीं बहुव्रीहिसमासे एवं वदामः चेत् तदेव आनन्दम् इति पदस्य यदा अस्माकम् उक्तं खलु आनन्दवान् इति यदा हर्ष आदित्वात् मत्वर्धीयो अत्स्मृतिः इति उक्तं तत्रापि विरोधः भवति अतः तावत् न स्वीकरणीयम् इति अत्रापि नैयायिकैः तेषां मतस्य यदा वेदान्तवादिनः अद्वैतवेदान्तवादिनः मतस्य खण्डनम् आसीत् धन्यवादाः सर्वे सन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत्।